ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु शैक्षिकप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र एकत्रिंशः पाठः गतपाठः प्रवृत्तः। तस्य एकत्रिंशस्य पाठस्य आरम्भे अस्माभिः सर्वादौ सूत्रं पठितं महाराजा ठञ् इति। तत्र महाराज इत्यस्मात् शब्दात् सोऽस्य अभिजनः इत्यस्मिन् अर्थे ठञ् इति प्रत्ययः अस्माभिः पठितः। नैव सोऽस्य अभिजनः इति अर्थः न, सोऽस्य भक्तिः इत्यस्मिन् अर्थे। अभिजनः अर्थः तु सम्पन्नः। सोऽस्य भक्तिः इत्यस्मिन् अर्थे ठञ् प्रत्ययः पठितः। महाराजिकः इति रूपं साधितं। ततः अनन्तरं सूत्रं पठितं वासुदेवार्जुनाभ्यां वुन् इति। तत्र वासुदेव इति शब्दात् अर्जुन इति च शब्दात् वुन् इति प्रत्ययः भवति सोऽस्य भक्तिः इत्यस्मिन् अर्थे। अतः वासुदेवकः अर्जुनकः इति रूपद्वयम् अत्र अस्माभिः साधितं। समीचीनं। ततः परं सूत्रम् अस्माभिः पठितं गोत्रक्षत्रियाख्येभ्यो बहुलं वुञ् इति। तत्र सोऽस्य भक्तिः इत्यस्मिन् अर्थे गोत्रवाचकेभ्यः शब्देभ्यः अथवा क्षत्रियवाचकेभ्यः शब्देभ्यः तत्र बहुलं वुञ् प्रत्ययः भवति इति अर्थः अस्य सूत्रस्य पठितः। उदाहरणानि च दृष्टानि। ग्लुचुकायनिः भक्तिः अस्य इति ग्लौचुकायनः इति गोत्रान्तात् वुञः उदाहरणं दृष्टं। क्षत्रियवाचकात् वुञः उदाहरणं नाकुलकः इति पठितं। नकुलः भक्तिः अस्य इति नाकुलकः इति। सूत्रे बहुलग्रहणम् अस्ति इति कृत्वा पाणिनः भक्तिः अस्य इति कृत्वा पाणिनीयः इत्येव प्रयोगः भवति। अन्यथा पाणिनकः इति अनिष्टः प्रयोगः भवति स्म। अतः पाणिनीयः इत्येव प्रयोगः तत्र श्रूयते इति कृत्वा बहुलसामर्थ्यात् सः प्रयोगः अपि लभ्यते। तातः परम् अस्माभिः सूत्रम् आरब्धं जनपदिनां जनपदवत् सर्वं जनपदेन समानशब्दानां बहुवचने इति सूत्रम् अस्माभिः आरब्धं। सूत्रस्य अस्माभिः अर्थः दृष्टः यत् जनपदस्वामिवाचिनां बहुवचने जनपदवाचिनां समानश्रुतीनां जनपदवत् सर्वं स्यात् प्रत्ययः प्रकृतिश्च जनपदतद्बुद्ध्योश्च इत्यादि प्रकरणम् अत्र गृह्यते। तत्र विद्यमानैः सूत्रैः याभ्यः प्रकृतिभ्यः ये प्रत्ययाः विधीयन्ते ताभ्यः एव प्रकृतिभ्यः त एव प्रत्ययाः प्रकृते अपि भवन्ति। सम्यक्। परन्तु तत्र जनपदवाचिनां जनपदस्वामिनः ये वर्तन्ते ते भक्तिः यस्य इति एतादृश अर्थे प्रकृते यथा विहितं प्रत्ययो भवति। न वुञ् मुञ् मुञ् इति वुञः अनुवर्तनं भवति खलु। नैव वुञः अनुवर्तनं कर्तव्यमिति न, तदेव जनपदतद्बुद्ध्योश्च इत्यत्र यथा प्रकृतिः यथा च प्रत्ययः तद्वद् अत्र व्यवस्था अवगन्तव्या इति अस्माभिः तत्र पठितम्। एवं खलु। तत्र उदाहरणमपि दृष्टम्। अङ्गाः जनपदः भक्तिः अस्य आङ्गकः इति।
अङ्गाः क्षत्रियाः भक्तिः अस्य आङ्गकः इति अस्ति खलु, मूले एव तत्र उक्तं खलु, अङ्गाः जनपदभक्तिः अस्य आङ्गकः, अङ्गाः क्षत्रियाः भक्तिः अस्य आङ्गकः, एवं रीत्या प्रकृते रूपं भवति इति विशिष्टे अर्थे तत्र नाम प्रकरणान्तरे प्रकृतिप्रत्ययव्यवस्था अत्रापि दृष्टा, नाम स्वस्य भक्तिः इत्यस्मिन् अर्थे। अङ्गाः जनपदभक्तिः अस्य आङ्गकः, अङ्गाः क्षत्रियाः भक्तिः अस्य सोऽपि आङ्गकः एव भवति इति अर्थः तत्र विशिष्टः दृष्टः। तत्र बहुवचने किम् इति प्रत्युदाहरणं पुरस्कृत्य व्याख्यात्रा उक्तं गतपाठस्य अन्ते किम् एकवचनद्विवचनयोः सत्यपि शब्दभेदे अतिदेशो भवति, यथा आङ्गो वा आङ्गौ वा भक्तिः अस्य आङ्गकः इत्युक्तम्। समीचीनम्। ततः एतावान् विषयः अस्माभिः गते पाठे पठितो वर्तते। एवञ्च अयं तत्र तद्धितेषु शैषिकप्रकरणस्य 31 पाठः सम्पन्नः। इदानीं तावत् तद्धितेषु शैषिकप्रकरणस्य अस्य 32 पाठः आरब्धः भवति। तत्र वयं इदानीम् अग्रे जनपदिनां जनपदवत् सर्वं जनपदेन समानशब्दानां बहुवचने इति सूत्रस्य व्याख्यायां व्याख्यात्रा मूले अनुक्तान्यपि प्रत्युदाहरणानि यानि विषयस्य स्पष्टतायै उच्यमानानि सन्ति तानि प्रत्युदाहरणानि वयं द्रक्ष्यामः। तत्र पृच्छति सः, प्रकृतिश्चेति किम्? मूले उक्तं खलु, सूत्रार्थकरणसमये पश्यन्तु, समग्रं सूत्रार्थं पश्यन्तु। जनपदस्वामिनां बहुवचने जनपदवाचिनां समानश्रुतीनां जनपदवत् सर्वं स्यात्, जनपदवत् सर्वमपि स्यात्, प्रत्ययः प्रकृतिश्च, प्रकृतिरपि तथैव भवेत् इति। यथा जनपदतद्वद्योश्च इत्यत्र गृहीता तद्वत्। अतः प्रकृतिश्चेति किं नाम सूत्रार्थकरणसमये प्रकृतिः इति कुतः उच्यते इति चेत् तत्र प्रतिपाद्यते, मद्राणां राजा माद्रः इति कथयति। एवं खलु। तर्हि तत्र मद्राणां राजा माद्रः इत्यत्र कथयति, द्वयं मगधकलिङ्गसूरमसादण इति पूर्वं खलु पठितम्। इत्यण नाम तेन अणप्रत्ययो भवति। कथयति अग्रे, माद्रो भक्तिः अस्य इत्यर्थे अतिदेशात् माद्रस्य मद्रत्वे सति मद्रुज्योः कन्निति कनि माद्रगिति सिद्ध्यति। पूर्वं तु उक्तवान्, नाम तत्र पूर्वं जनपदवत् सर्वं स्यात् प्रत्ययः प्रकृतिश्च इति खलु उक्तं। तर्हि मद्राणां राजा माद्रः इत्युच्यते। तर्हि प्रकृते या प्रकृतिः वर्तते, मद्र इत्येव खलु प्रकृतिः वर्तते बहुवचनान्तः, तत्र द्वयं मगधकलिङ्गसूरमसादण इत्यनेन अणप्रत्ययः भवति। नाम जनपदतद्वद्योश्च इत्यत्र एषा प्रकृतिः न परिगणिता प्रायः, अतः एव प्रकृते तद्वद्प्रत्ययो न भवति इत्युच्यते इति। एतदर्थम् इदं प्रत्युदाहरणं व्याख्यात्रा आरब्धम् इति भाति। अग्रे तु भिन्नः विषयः, किं माद्रः भक्तिः अस्य इति अतिदेशात् माद्रस्य मद्रत्वे सति मद्रुज्योः कन्निति माद्रक इति सिद्ध्यति। नाम माद्रक इति शब्दः अपि तेन साधितो वर्तते, परन्तु प्रकारान्तरेण साधितो वर्तते। सम्यक्। तर्हि इमानि उदाहरणानि यद्यपि मूले नोक्तानि, तथापि व्याख्यात्रा विषयस्य अधिकस्पष्टतायै अत्र इमानि प्रत्युदाहरणानि उपस्थापितानि।
एवं खलु। ततः एवम् अस्मिन् सूत्रे एतावानेव विशेषः अत्रैव च सम्पन्नो भवति। इदानीं वयम् अग्रिमं सूत्रं प्रति गच्छामः, अग्रिमे सूत्रे प्रविशामः। अग्रिमं च सूत्रं भवत्येवं कथं तेन प्रोक्तं तेन इति तृतीयाविभक्तेः एकवचनान्तं रूपं भवति। प्रोक्तं प्रोक्तम् इति प्रथमान्तं पदं भवति। प्र उपसर्गपूर्वकवचधातोः क्तप्रत्यये सति प्रोक्त इति रूपं सिद्धं भवति। तस्य प्रथमाविभक्तेः एकवचने नपुंसकलिङ्गे इदं रूपं भवति। प्रोक्तं सम्यक्। तत्र उच्यते व्याख्यात्र सूत्रार्थः क्रियते, परन्तु प्रकृते किं किम् अनुवर्तते तदस्माभिः द्रष्टव्यम्। अत्र प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तत्थिताः प्रागदीप्यतो समर्थानां प्रथमाः द्वा शेषे इति एतत् सर्वमपि अनुवर्तते। तत्र सूत्रार्थः उच्यते अस्मिन् अर्थे। कस्मिन् अर्थे? तेन प्रोक्तम् इत्यस्मिन् अर्थे। तृतीयान्तात् यथा विहितं प्रत्ययाः स्युरित्यर्थः। नाम तृतीयान्तात् अत्र यथा विहितं प्रत्ययः नाम यथा योग्यं ये प्रत्ययाः नाम शैशिके प्रकरणे तत्र याभ्यः प्रकृतिभ्यः ये प्रत्ययाः विहिताः ते अस्मिन् अर्थे अपि भवन्ति इत्यर्थः। एवं खलु। अथवा नोक्ताः तर्हि औत्सर्गिकः अणतु भवत्येव। उदाह्रियते किं पाणिनिना प्रोक्तं पाणिनीयम् इति। पाणिनीयमिति कथयति व्याकरणमिति शेषः। अग्रे उच्यते वृद्धाच्छः। नाम वृद्धाच्छः इत्यनेन सूत्रेण वृद्धसंज्ञकः खलु पाणिनिशब्दः। अतः तेन प्रोक्तम् इत्यस्मिन् अर्थे च प्रत्ययो भवति। पठिष्यते एवं च प्रत्ययो भवति। अतः सत्यम् अग्रे पठिष्यते एतावता तस्येदम् इत्यस्मिन् अधिकारे वृद्धाच्छः इति यत् पठितं तद् एतावता नागतं खलु, अथवा आगतं वा इति न स्मरामि। क्षणमेकं। वृद्धाच्छः नैव पठितमस्ति, पूर्वं पठितमस्ति, भवतु नाम। तर्हि तेन छप्रत्ययः अत्र भवति इति। तर्हि पाणिनि छ आयनैनीयः फडगजगां प्रत्ययादीनाम् इत्यनेन सूत्रेण तस्य छकारस्य ई आदेशः वृद्ध ईय धकारोत्तरवर्तिनः अकारस्य लोपः यस्य चैत्यनेन ततः पाणिन् इकारस्य लोपः खलु भवति। पाणिन् ईय पाणिनीयसु प्रत्ययः सुस्थाने अं पूर्वरूपादिकं विधाय पाणिनीयम् इति रूपं सिद्धं भवति इत्यर्थः। समीचीनम्। अस्मिन् सूत्रे तावत् एतावानेव विशेषो वर्तते। व्याख्याता किमपि कथयति प्रथमं प्रकाशितं प्रोक्तम् इति। प्रथमतया यत् प्रकाशितं भवति, प्रथमतया यत् प्राकाश्यम् आगच्छति यस्य मुखात् तदेव अत्र प्रोक्तम्। अतएव तत्र प्र इत्युपसर्गस्य उपयोगः कृतः वर्तते। प्रकृष्टेन उक्तम् अथवा प्रकृष्टतया उक्तं यत् तत् प्रोक्तम्, अर्थात् प्रथमतया एव यद् उक्तं वर्तते तद्वा अत्र प्रोक्तम् इत्यनेन शब्देन अवगन्तव्यम्। एवं खलु।
अग्रे कथयति नेह देवदत्तेन अध्यापितम् अथवा मया अध्यापितम् इति वा देवदत्तेन किमपि अध्यापितं तदपि उक्तमेव खलु अध्यापनमपि एकप्रकारकं वचनमेव खलु मुखात् किमपि उक्तम् अतः एव अध्यापनं सम्पन्नं खलु तत्तु दैवदत्तं देवदत्तीयं वा इत्यादि किमपि न भवति तत्र तादृश अर्थे तेन प्रोक्तम् इत्यस्मिन् अर्थे प्रत्ययो न भवति यतः प्रथमतया देवदत्तेन यदध्याप्यमानं वर्तते तत् प्रथमतया प्रकाशितं वर्तते इति नास्ति प्रथमतया प्राकाश्यम् आगतं वर्तते इति नास्ति यथा पाणिनेः सूत्राणि तु तेनैव रचितानि आम् मया यदि किमपि प्रथमतया अधुनैव प्रकाश्यते नाम अधुनैव किमपि उच्यते तत् प्रोक्तं भवितुमर्हति परन्तु मया सूत्रकारस्य सूत्राणि आदाय कौमुद्याः सिद्धान्तान् आदाय नाम कौमुद्याः नाम भाष्यस्यैव सिद्धान्ताः अपरेषां सिद्धान्तान् आदाय अहं पाठयन्नस्मि तान् वदन्नस्मि ते सिद्धान्ताः उक्ताः जायमानाः वर्तन्ते मम मुखात् तर्हि तेषां न प्रोक्तत्वम् इति भेदः अत्र बुद्धौ नितान्तम् अस्माभिः स्थापनीयः समीचीनं ततः प्रकृते आम् एतत् सूत्रे तु एतावानेव विशेषः अग्रे इदानीम् अग्रिमं सूत्रं पश्यामः अग्रिमं सूत्रं किं कथयति इति तत्र उच्यते तित्तिरिवरतन्तु खण्डिकोखाच्छण इत्यस्ति अग्रिमं सूत्रम् किं कथ्यते चेत् तत्र आदौ सूत्रस्य पदच्छेदं पश्यामः तित्तिरिवरतन्तु खण्डिकोखात् इति एकं पदं वर्तते पञ्चमी विभक्तेः एकवचनान्तं पदं भवति क्षण इति अपरं पदं भवति प्रथमान्तम् एवं खलु पञ्चम्यन्तं यत् पदम् अस्माभिः अधुनैव श्रुतं तित्तिरिवरतन्तु खण्डिकोखात् इति तस्य पञ्चम्यन्तस्य विग्रहं पश्यामः कथं विग्रहः तित्तिरिश्च वरतन्तुश्च खण्डिकश्च उखश्च तित्तिरिवरतन्तु खण्डिकोखं तस्मात् तित्तिरिवरतन्तु खण्डिकोखात् समाहारद्वन्द्वः वर्तते समाहारद्वन्द्वात् पञ्चमीविभक्तेः एकवचने नपुंसकलिङ्गे इदं रूपं भवति समस्तपदं नपुंसकलिङ्गे भवति समस्तपदस्य अन्तः विद्यमानानि पदानि अपि नपुंसकलिङ्गे एव भवेयुः इति तु नास्ति खलु अस्तु तच्च अस्माभिः समासप्रकरणे विस्तरेण पठितं खलु अस्तु ततः किं अत्र अनुवर्तते इति चेत् तेन प्रोक्तम् इति सर्वमपि अनुवर्तते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे इत्यादिकं सर्वमपि अत्र अनुवर्तते सम्यक् ततः सूत्रार्थः कर्तव्यः व्याख्याता कथयति किं कथयति पश्यन्तु तेन प्रोक्तमित्येव नाम तदनुवर्तते अस्तु अग्रे गच्छामः तित्तिरि वरतन्तु खण्डिक उख येभ्यः उक्तविषये क्षण स्यात् उक्तः विषयः कः तेन प्रोक्तम् इत्यस्मिन् विषये क्षण इति प्रत्ययो भवति इत्यर्थः अग्रे किमपि कथयति किं कथयति इद आरभ्य कुत आरभ्य तित्तिरिवर्तन्तु इत्यादिसूत्रादारभ्य तेनैकदिक् इति सूत्रं क्व वर्तते अस्य पादस्य 12शततमं सूत्रं वर्तते किं तेनैकदिक् इदं सूत्रं कथितं वर्तते इति चेत् 200शततमं सूत्रमिदं वर्तते सम्यक् तर्हि किमुच्यते इदारभ्य तेनैकदिक् इति पर्यन्तं
प्रोक्ते वेदे भवन्ति। प्रोक्तः वेदः इत्यस्मिन् अर्थे अत्र प्रत्ययाः भवन्ति। कुतः कथयति? शौनकादिभ्यश्छन्दसि इति अत्रैव सविधेव एकं सूत्रं भवति। यदि वयम् अष्टाध्यायीम् उद्घाट्य पश्यामः, तित्तिर्वर्तन्तु खण्डिकोखाचण् इत्येतः अग्रे एव सविधेव शौनकादिभ्यश्छन्दसि कथयति? इति छन्दोग्रहणस्य ततः पूर्वं तत उत्तरं चापकर्षणानुवृत्त्योरभ्युपगमात्। नाम शौनकादिभ्यश्छन्दसि इति सूत्रात् एतत् सूत्रं प्रति, नाम पूर्वं विद्यमानं सूत्रं प्रति तित्तिर्वर्तन्तु खण्डिकोखाचण् इत्यत्र छन्दसि इति पदस्य ग्रहणं क्रियते। नाम वैदिकी एषा व्यवस्था, वेदे तथा भवति इति। अपि च तत्र अपकर्षणं क्रियते ततः उत्तरतः, नाम तेनैकदिक् इत्यतः च पूर्वं, नाम 12-शततमं सूत्रं यद् वर्तते ततः पूर्वं च यानि सूत्राणि वर्तन्ते तत्रापि शौनकादिभ्यश्छन्दसि इत्यतः छन्दसि इत्यस्य अनुवर्तनं भवति। नाम अपकर्षणम् अपि अत्र छन्दसि इत्यस्य पदस्य भवति। नाम अग्रे विद्यमानेभ्यः सूत्रेभ्यः गतसूत्रं प्रति अपकृष्यते इदं पदं छन्दसि। ततः नाम शौनकादिभ्यश्छन्दसि इत्यतः च अग्रे यानि सूत्राणि वर्तन्ते तानि सूत्राणि प्रति अपि छन्दसि इति पदम् अनुवृत्त्या आयात्येव तैनैकदिक् इति सूत्रं यावत्। सम्यक्। तदेव तत्र उक्तं। तैनैकदिक् इति पर्यन्तं तदेव एषा स्पष्टता एतेन क्रियमाणा वर्तते। कथयति? अत्र क्षणादिप्रत्ययान्तानामेव केवलानां प्रयोगः। क्षणणिनि इत्यादयः प्रयोगाः अग्रे वक्ष्यन्ते। तेषामेव किमुक्तम्? अत्र क्षणादिप्रत्ययान्तानाम् येषां केवलानां न प्रयोगः, केवलानाम् एव प्रयोगः इति न, केवलानां न प्रयोगः, नाम एतेषाम् एव केवलानां प्रयोगः भवति इति न कथयति। किन्तु अध्येतृवेदितृप्रत्ययशिरस्काणामेव इत्यतः न, अध्येतृवेदितृप्रत्ययशिरस्काणाम्, अध्येतृवेदितृप्रत्ययाः ये भवन्ति तेऽपि प्रत्ययाः अत्र भविष्यन्ति इति तच्छिरस्काणामेव इत्यत आह। किमाह? मूले पश्यन्तु, छन्दो ब्राह्मणानि इति तद्विषयता। अत्र किञ्चित् अवधानं कर्तव्यम्। तत्र भवन्तः स्मरेयुः, तत्र रक्ताद्यर्थकप्रकरणस्य अन्तिमं सूत्रं पठितमासीत् अस्माभिः। किं? छन्दो ब्राह्मणानि च तद्विषयाणि। किं तेन उच्यते? छन्दांसि ब्राह्मणानि च प्रोक्तप्रत्ययान्तानि तद्विषयाण्येव स्युः। तत्रापि कः अर्थः तस्य? अध्येतृवेदितृप्रत्ययं विना न प्रयोज्यानि इत्यर्थः। नाम अध्येतृवेदितृप्रत्ययं विना छन्दो ब्राह्मणानि नैव प्रयोज्यन्ते, तद्विषयाणि इत्युक्तं तत्र। नाम तद्विषयाणि स्युः। नाम अध्येतृवेदितृप्रत्ययं विना न प्रयुज्यन्ते इति तद्विषयत्वेन किं गृह्यते? प्रत्यययुक्तानि एव एतानि प्रयुज्यन्ते, छन्दोवाचकाः शब्दाः ब्राह्मणवाचकाश्च शब्दाः इति, तद्विना न प्रयोज्यन्ते इति तत्र उक्तम्। अतः सा या व्यवस्था तत्र अस्माभिः पठिता सा किञ्चित् बुद्धौ स्थापनीया। समीचीनम्। अस्तु, सम्यक्। ततः एषा स्पष्टता कृता। तदेव तद्विषये इति। तर्हि छन्दो तदेव उक्तवान् खलु, छन्दो ब्राह्मणानि च तद्विषयाणि इति तद्विषयता। तद्विषयता इत्यनेन किम् अवगन्तव्यं? तदेव अध्येतृवेदितृप्रत्ययशिरस्कत्वनियम इत्यर्थः। अध्येतृवेदितृप्रत्ययाः अत्र प्रयोक्ष्यन्ते इति। आदौ अत्र ये क्षण अपि च णिनि एते प्रत्ययाः प्रयुक्ताः ते एव केवलाः अत्र भवन्ति इति न।
ते भविष्यन्ति ततः अत्र अध्येतृ वेदितृ प्रत्ययोऽपि भविष्यति इति अत्र नियमः क्रियते। अतः किञ्चित् इतः अग्रे पठ्यमानेषु सूत्रेषु तेन प्रोक्तम् इत्यत्र अस्मिन् अधिकारे यानि सूत्राणि उक्तानि तत्र किञ्चित् जागरूकैः भाव्यम्। यदि छन्दो ब्राह्मणवाचकाः शब्दाः तत्र गृहीष्यन्ते तर्हि अध्येतृ वेदितृ प्रत्ययं विना तेषां प्रयोगः न कर्तव्यः। अतः एषा तद्विषयता अत्र बुद्धौ अग्रे किञ्चित् बुद्धौ स्थापनीया स्मर्तव्या च छन्दो ब्राह्मणानि तद्विषयाणि इति यत् सूत्रं पठितं तत् सूत्रगता च व्यवस्था अस्माभिः अत्र स्मर्तव्या। एवं खलु। अतः इति तत्र कश्चन नाम सूत्रस्य अर्थं भवन्तः अवगच्छेयुः कर्तुं शक्नुयुः तदर्थम् अपेक्षितान् अंशान् बोधितवान् ग्रन्थकारः। सम्यक्। तर्हि तित्तिरिवर्तन्तु खण्डिकोखाचन इत्यस्य अर्थः कः कर्तव्यः? तेन प्रोक्तं सम्यक् इत्यस्मिन् अर्थे तत्तेन इति तृतीयान्तं खलु प्रथमं पदं वर्तते। अतः तृतीयान्तेभ्यः एव शब्देभ्यः अथवा तृतीयान्तशब्दात् एव अत्र क्षणप्रत्ययो भविष्यति। एवं खलु। एवं खलु। तर्हि तित्तिरि नाम तृतीयान्तात् तित्तिरि वर्तन्तु खण्डिक अपि च उख इति एभ्यः शब्देभ्यः क्षण इति प्रत्ययो भवति। सम्यक्। एवं खलु। अतः तेन प्रोक्ते वेदे इति अर्थः अत्र अवगन्तव्यः अस्माभिः अग्रे। अपि च तदेव तदधीते तद्वेद इति अर्थः अपि इति अर्थम् अत्र पुरस्कृत्य एव अस्माभिः अग्रे उदाहरणानां रूपसिद्धिः कर्तव्या भविष्यति। सम्यक्। तत्र मूले उदाह्रियते तित्तिरिणा प्रोक्तम् अधीयते। पश्यन्तु तित्तिरिणा प्रोक्तम् आदौ प्रोक्तार्थः तेन प्रोक्तं तदनन्तरम् अधीयते नाम अध्येतृवेदितृ अर्थोऽपि अत्र वर्तते। कुतः छन्दो ब्राह्मणानि तद्विषयाणि इति नियमानुसारेण। तर्हि प्रयोगः कः साधनीयः? तैत्तिरीयाः इति प्रयोगः खलु साधनीयः वर्तते। तत्र कथयति प्रोक्ते वेदे क्षण तित्तिरिणा प्रोक्तम् अथवा तित्तिरिणा प्रोक्तः वेदः इत्यस्मिन् अर्थे क्षणप्रत्ययः आदौ केन तित्तिरिवर्तन्तु खण्डिकोखा क्षण तस्य इ आदेशः तित्तिरि ईय। सम्यक्। अग्रे कथयति तैत्तिरीयः शाखाभेदः शाखाभेदविशेषः कश्चन तैत्तिरीयो भवति। एवं खलु। तम् अधीयते विदन्ति वा इति अण्। तं शाखाभेदविशेषं ये अधीयते अथवा विदन्ति ये जानन्ति तस्मिन् अर्थे अत्र अण् भवति। सम्यक्। तर्हि का स्थितिः तत्र जाता? आदौ क्षणि सति का स्थितिः सम्पन्ना नाम किं सम्पन्नं क्षणि सति इति चेत् तित्तिरि इति शब्दः खलु प्रथमः ह्रस्व इकारान्तः तित्तिरि क्षण आदिवृद्धिः तैत्तिरि छ आदिवृद्धेः पूर्वम् इ आदेशः तित्तिरि ईय आदिवृद्धिः तैत्तरि ईय ततः तैत्तिरि इत्यस्य रेफोत्तरवर्धिनः इकारस्य लोपः तैत्तिर् ईय तैत्तिरीय इति रूपम् एतावता तत्र लभ्यते। एवं खलु। तदेव कथयति नाम तैत्तिरीयः शाखाभेदः। तत्र तैत्तिरीयः इति कथं लब्धं नाम तित्तिरिणा प्रोक्तं किं भवति?
प्रोक्तः वेदः तैत्तिरीयः, सः शाखाभेदः वर्तते। तमधीयते विदन्ति वा इत्यस्मिन् अर्थे अत्र अणप्रत्ययोऽपि वक्तव्यः। सम्यक्। ततः यतः नियमः कृतः वर्तते, छन्दो विषयाणि छन्दो ब्राह्मणानि च तद्विषयाणि, यतः अध्येतृ वेदितृ अर्थं विना एतयोः प्रयोगः एव न कर्तव्यः इति। सम्यक्। तर्हि केन अण तदधीते तद्वेद, कस्मात् शब्दात्? तैत्तिरीय इति निष्पन्नात् शब्दात् अण। ततः अग्रे गच्छति, प्रोक्ता लुक् इति तस्य लुगिति भावः, नाम एतेन सूत्रेण तस्य लुक् भवति, सः अण तत्र न श्रूयते। तर्हि आहत्य किं रूपं? तैत्तिरीय, बहुवचने जस् प्रत्यय जसि सति तैत्तिरीयाः इति रूपं सिद्धं भवति। सम्यक्। एकवचने तैत्तिरीयः अथवा तैत्तिरीयौ इत्यपि शक्येत। सम्यक्। ततः अग्रे कथयति, वारतन्तवीयाः। द्वितीयः शब्दः कः वर्तते? पश्यन् तत्र वरतन्तु इति कथं विग्रहः इति चेत् तत्र वरतन्तुना, नाम तद् मूले तानि रूपाणि न दत्तानि, अस्माभिः साधनीयानि इत्यर्थः। वरतन्तुना प्रोक्तम् अधीयते। आदौ वरतन्तुना प्रोक्तम् इत्यस्मिन्नेव अर्थे आदौ छणप्रत्ययः भविष्यति, एवं खलु? तर्हि वरतन्तु छण, छ स्थाने इ आदेशः, णित्वात् आदिवृद्धिः, वारतन्तु छ, वारतन्तु ईय, ओर्गुणः, वारतन्तो ईय, अवादेशः, वारतन्तव ईय, वारतन्तवीय। तं वारतन्तवीयम् अधीयते विदन्ति वा इत्यस्मिन् अर्थे तत्र अणप्रत्ययः भवति। अणः प्रोक्तात् लुक् इत्यनेन लुक् भवति, अतः बहुवचने जसि सति वारतन्तवीयाः इति रूपं भवति। सम्यक्। अग्रिमः शब्दः वर्तते खण्डिक इति खलु शब्दः। तर्हि तत्र कथं विग्रहः? खण्डिकेन प्रोक्तः वेदः इत्यस्मिन् अर्थे क्षणप्रत्ययः, खण्डिकक्षण, खाण्डिक ईय, खाण्डिक ईय, खाण्डिकीय सुप्रत्ययः, क्षन्तव्य, खाण्डिकीय। तर्हि खाण्डिकीयम् अधीयते विदन्ति वा इत्यस्मिन् अर्थे जस् प्रत्ययः, खाण्डिकीय अस्, खाण्डिकीयास् सस्य ऋत्वे विसर्गे सति खाण्डिकीयाः इति रूपं भवति सिद्धं। सम्यक्। ततः औखीयाः, उखेन प्रोक्तः वेदः, तत्र औखीयः तमधीयते विदन्ति वा इत्यस्मिन् अर्थे तदधीते तद्वेद इत्यनेन सूत्रेण अणप्रत्ययो भवति, तस्य अणः लुक्। औ एवं तत् प्रोक्ता लुक् इत्यनेन लुकि सति, ततः जसि सति औखीयाः इति रूपं सिद्धं भवति इति। इमानि उदाहरणानि, यद्यपि मूले एकमेव उदाहरणम् उक्तम्, अन्यानि उदाहरणानि अस्माभिः स्वतः अवगन्तव्यानि इति कृत्वा तानि अत्र नोपन्यस्तानि। एकमेव उदाहरणं प्रदत्तम् इत्यर्थः। सम्यक्। ततः अग्रे कथयति व्याख्याता, किं कथयति पश्यन्तु। तित्तिरिणा प्रोक्तः श्लोकः इत्यत्र तु न, छन्दसि इत्यनुवृत्तेः। तित्तिरिणा प्रोक्तः वेदः इत्येव अर्थः अत्र ग्राह्यः। तित्तिरिणा प्रोक्तः श्लोकः इत्यत्र क्षणप्रत्ययः न भवति। कुतः? प्रकृते छन्दसि, नाम तत्र प्रोक्तः वेदः इत्येव अर्थः अत्र अपेक्षितः।
कथयति छन्दश्शब्देन च कल्पसूत्राणामपि न ग्रहणम् इत्यपि अत्र काचित् स्पष्टता क्रियमाणा अस्ति। छन्दश्शब्देन कल्पसूत्राणामपि ग्रहणं न कर्तव्यं। कथयति तेषां संग्रहात्मकत्वात् नाम कल्पसूत्राणि वेदो न भवन्ति। तेषां सर्वशाखागतविधिवाक्यसङ्ग्रहात्मकत्वात् नाम सर्वासु शाखासु यानि विधिवाक्यानि उक्तानि वर्तन्ते तद्विधिवाक्यत्वेन तेषां सङ्ग्रहात्मकत्वम् उच्यते। अतः कल्पसूत्राणि न वेदः। अतः नाम कल्पसूत्राणामपि अत्र ग्रहणम् अस्माभिः कर्तुं नैव शक्यते इति। एवं खलु इति एतावान् कश्चन विशेषः तित्तिर्वर्तन्तु खण्डिकोखाछण इत्यस्मिन् सूत्रे उक्तः। तर्हि पश्यन्तु सर्वेपि एते वेदस्य प्रोक्तारः आसन् एते ऋषयः तित्तिरिः वरतन्तुः खण्डिकः उखश्च। सम्यक् इदानीम् अग्रिमं सूत्रम् अस्माभिः वर्तते प्रवेष्टव्यम्। किं कथयति अग्रिमं सूत्रम् इति चेत् तत्र सूत्रमादौ पश्यामः। काश्यपकौशिकाभ्यां ऋषिभ्यां निनिः इति। एवं किल तत्र काश्यपकौशिकाभ्याम् इति एकं पदं पञ्चमी विभक्तेः द्विवचनान्तमिदं पदं भवति। णिनिः इति प्रथमान्तं भवति। तत्र काश्यपश्च कौशिकश्च काश्यपकौशिकौ ताभ्यां काश्यपकौशिकाभ्याम् इतरेतरयोगद्वन्द्वसमासः अत्र भवति। ऋषिभ्याम् इति द्वितीयं पदं वर्तते सूत्रे, तत्रापि पञ्चमी अस्ति, द्विवचनं च वर्तते। णिनिः इति प्रथमान्तम् इत्युक्तमेव प्रकृते तेन प्रोक्तम् इति अनुवर्तते। ततः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्येतदपि सर्वमत्र लभ्यते अनुवर्तते। सम्यक्। ततः सूत्रस्य अर्थः व्याख्याता किं कथयति? तेन प्रोक्तम् इत्येव छस्यापवादः। कथं सूत्रार्थः कर्तव्यः नाम तेन प्रोक्तम् इत्यस्मिन् अर्थे ऋषिवाचकः शब्दः यः काश्यप इति कौशिक इति च तस्मात् शब्दात् णिनि इति प्रत्ययो भवति इत्युच्यते। तेन प्रोक्तम् इत्यस्मिन् अर्थे। तर्हि उदाह्रियते मूले पश्यन्तु। काश्यपेन प्रोक्तमधीयते काश्यपिनः। अत्रापि तद्विषयता अस्ति। छन्दो ब्राह्मणानि तद् विषयाणि इति तत् स्मर्तव्यम्। उक्तं खलु अत्र प्रत्यान्तानामेव केवलानां न प्रयोगः, किन्तु अध्येतृवेतृप्रत्ययशिरस्काराणामेव। तच्च छन्दो ब्राह्मणानि इति सूत्राणि, छन्दो ब्राह्मणानि च तद्विषयाणि इति सूत्रस्य वयं पठनं कृतवन्तः। अतः नायं विषयः भ्रमाय इति अहं विश्वसिमि, विभावयामि। भवतु। तर्हि किमुच्यते? काश्यपेन प्रोक्तम् अधीयते काश्यपिनः। तर्हि प्रकृते काश्यपेन प्रोक्तम् इत्यस्मिन् अर्थे काश्यपशब्दात् णिनि प्रत्ययो भवति। तदेव व्याख्याता कथयन् अस्ति। काश्यपशब्दात् णिनिः। एवं खलु? णिनिः इत्येतस्य इन् इति अवशिष्यते। तदेव कथयन् अस्ति व्याख्याता। णकारः इति केन चुटु। एवं खलु? नकारात् इकार उच्चारणार्थः। नकारात् यः इकारः वर्तते सः तु उच्चारणार्थक एव वर्तते केवलः। तर्हि का स्थितिः जाता? काश्यप णिनि, काश्यप इनि, काश्यप इन्।
पर्जन्यवलक्षणप्रवृत्त्या आदिवृद्धिः काश्यप इन् यस्य चैतन्येन पकारोत्तरवर्तिनः अकारस्य लोपः काश्यपु इन् काश्यपिन् इति रूपं सिद्धं सम्यक् तत्र कथयति काश्यपिन् शब्दात् प्रोक्ता लुक् नाम तदेव काश्यपिन् शब्दात् प्रकृते तदधीते तद्वेद इत्यस्मिन् अर्थे अणपि खलु वक्तव्यः यतः विग्रहः कथं कृतः वर्तते काश्यपेन प्रोक्तम् अधीयते काश्यपिनः स च विग्रहः तदेव छन्दो विषयाणि च तद् छन्दो ब्राह्मणानि तद् विषयाणि इति सूत्रानुरोधेन लभ्यते सम्यक् कथयति तर्हि काश्यपिन् शब्दात् प्रोक्ता लुक् इति अध्येतृप्रत्ययस्याणो लुक् इति भावः तदेव तदधीते तद्वेद इत्यनेन काश्यपिन् इत्यस्मात् शब्दात् यः अणप्रत्ययः क्रियते तस्य लुक् भवति सम्यक् तर्हि रूपं किं लभ्यते बहुवचने काश्यपिनः इति रूपं लभ्यते काश्यपि काश्यपिनौ काश्यपिनः इति रूपं तत्र प्राप्तं भवति अग्रे उच्यते एवं कौशिकिनः कौशिकित्यपि शब्दः वर्तते खलु ऋषिवाचकः तत्र कथयति कौशिकिनः इति उदाहरणं तर्हि कथं तत्र विग्रहः कौशिकेन प्रोक्तम् इति विग्रहः कर्तव्यः न समग्रः विग्रहः तु कौशिकेन प्रोक्तम् अधीयते इति भविष्यति तर्हि कौशिक इति शब्दात् तेन प्रोक्तम् इत्यस्मिन् अर्थे णिनि प्रत्ययः केन सूत्रेण काश्यपकौशिकाभ्यां ऋषिभ्यां णिनिः णिनिः इत्यस्य किमवशिष्यते इनि तस्यापि किमवशिष्यते इन् एवं खलु अतः कौशिक इन् पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धिः कौशिक इन् कौशिक यस्य चैतन्येन अकारलोपः कौशिक इन् कौशिकिन् इति सिद्धं भवति कौशिकिन् इति शब्दात् तदधीते तद्वेद इत्यनेन अण् तदपि छन्दो ब्राह्मणानि तद्विषयाणि इति अनुरोधेन तस्य प्रोक्ता लुक् इत्यनेन लुक् भवति कौशिकिन् इति शब्दात् प्रथमाविभक्तेः बहुवचने जसि सति कौशिकिनः इति रूपं तत्र सिद्धं भवति सम्यक् इति सूत्रे यद्यपि एकमेव उदाहरणं प्रदत्तं द्वितीयम् उदाहरणं तु अध्येतृभिः स्वतैव अवगम्स्यते इति कृत्वा द्वितीयम् उदाहरणं नोक्तम् अविशेषात् साम्यत्वाच्च इदानीं तत्र प्रत्युदाहरणं किमपि उच्यमानम् अस्ति व्याख्यात्रा पश्यन्तु ऋषिभ्यां किम् एवमुक्तं खलु नाम ऋषिभ्याम् इत्युक्तं खलु अतः तत्र पृच्छति नाम ऋषिभ्यां नाम ऋषिभ्याम् इति कुतः उक्तं सूत्रे कथयति इदानीन्तनेन काश्यपेन प्रोक्तं काश्यपीयं तत्र णिनिर्न भविष्यति तत्र तु क्षणेव भविष्यति इति अतः क्षन्तव्यः तत्र णिनिः न भविष्यति तत्र तु छप् प्रत्ययः एव भविष्यति वृद्धाच्छः इत्यनेन अतः काश्यपीयम् इति रूपं सिद्धं भवति सम्यक् इति नाम कुतः नाम इदानीन्तनः कश्चन काश्यपश्चेत् एवं खलु सः न ऋषिः खलु तस्य ऋषित्वं नास्ति अतः न भवति अस्तु एतावान् विशेषः एतत् सूत्रगतः वर्तते इदानीं वयम् अग्रिमं सूत्रं पठामः अग्रिमं च सूत्रं भवति एवं कथं कलापि वैशम्पायनान्ते वासिभ्यश्च इति तत्र उच्यते तेन प्रोक्तमित्येव तेन प्रोक्तम् इत्यस्मिन् अर्थे एव किं किम् अनुवर्तते पदच्छेदः कथं कलापि वैशम्पायनान्ते वासिभ्यः इति एकं पदं भवति
पञ्चमी विभक्तेः बहुवचनान्तं भवति। च इति अव्ययपदं भवति। कथं विग्रहः इति चेत् तत्र कलापि च वैशम्पायनश्च, कलापि वैशम्पायनौ, कलापि इत्यत्र कलापिन् इति नान्तं पदं तद्भवति, एवं खलु। अतः कलापि वैशम्पायनौ तयोः अन्ते वासिनः, कलापि वैशम्पायनान्ते वासिनः तेभ्यः, कलापि वैशम्पायनान्ते वासिभ्यः इति। अन्तेवासी इत्यत्रापि अन्तेवासिन् इति नकारान्तं मूलपदं भवति। सम्यक् शिष्यार्थे उपयुज्यते अन्तेवासी इति पदम्, एवं खलु। अतः सूत्रार्थः व्याख्यातारं पश्यन्तु, कथयति कलापि शिष्यवाचिभ्यः वैशम्पायनशिष्यवाचिभ्यश्च णिनिः स्यादित्यर्थः। नाम णिनिः प्रत्ययो भवति इति अर्थो वर्तते सूत्रस्य। कस्मिन् अर्थे? तेन प्रोक्तम् इत्यस्मिन् अर्थे। अपि च छन्दो ब्राह्मणानि च तद्विषयाणि इत्यनेन प्रकृते तद्विषयतापि गम्यमाना अस्ति इत्यपि न स्मर्तव्यं। नाम अध्येतृवेदितॄणां विना एतेषां प्रत्ययानां प्रयोगो न भविष्यति। नाम एतत् प्रत्ययान्तेभ्यः अध्येतृवेदितृणपि भविष्यति। नाम तदधीते तद्वेद इत्यस्मिन् इत्यनेन यः अस्मिन् अर्थे यः अण् विधीयते सोऽप्यण् अत्र भवत्येव इति। समीचीनं। ततः कथयति मूले व्याख्याता कथयति कलाप्यन्ते वासिभ्यः इति। मूले पश्यन्तु, कलाप्यन्ते वासिभ्यः इति उदाह्रियते इति शेषः। नाम कलाप्यन्ते वासिभ्यः उदाहरणं, नाम कलापिनः ये अन्तेवासिवाचकाः शब्दाः वर्तन्ते, नाम तच्छिष्यवाचकाः ये शब्दाः वर्तन्ते, तेभ्यः उदाह्रियते, नाम उदाहरणं प्रस्तूयते इत्यर्थः इति अत्र अवगन्तव्यमित्यर्थः। सम्यक्। ततः उदाहरणं किं दत्तं? हारिद्रविण इति। हारिद्रविण इति। तर्हि मूले पश्यन्तु कथं विग्रहः प्रदर्शितः। हरिद्रुणा प्रोक्तम् अधीयते हारिद्रविणः इति, एवं खलु। तर्हि तत्र स्पष्टयति व्याख्याता तत्र अग्रे कथयति। कः नाम हरिद्रुः तत् कथयति। हरिद्रुर्नाम कलापिनः शिष्यः, कलापि ऋषिः तस्य शिष्यः कः? हरिद्रुः। कथयति ततः प्रोक्ते णिनिः। कलापि वैशम्पायनान्तिभ्यश्च, कलापि वैशम्पायनान्तेवासिभ्यश्च इत्यत्र किं किम् अनुवर्तते तत्र बुद्धिः अपि तत्रापि अवधानं कर्तव्यं। काश्यपकौशिकाभ्यां ऋषिभ्यां णिनिः इत्यस्मात् णिनिः अनुवर्तते, एवं खलु। अत एव सूत्रार्थः तथा कृतः खलु। येभ्यः चापि णिनिः भवति इति व्याख्यात्रा उक्तं खलु। तेन प्रोक्तम् इति तु अस्ति एव, प्रत्ययः परश्च इत्यादयः अन्येपि अधिकाराः सन्ति एव, भवतु। तर्हि हरिद्रुः अस्ति कश्चन, कथयति ततः प्रोक्ते णिनिः, नाम हरिद्रुणा प्रोक्तमधीयते इति विग्रहः कृतः एव खलु। ततः आदौ हरिद्रुणा प्रोक्तम् इत्यस्मिन् अर्थे प्रत्ययेन भाव्यम्। अतः हरिद्रुणा प्रोक्तम् इत्यस्मिन् अर्थे णिनि प्रत्ययो भवति। कस्मात् शब्दात्? हरिद्रु इत्यस्मात् शब्दात्। अतः हरिद्रु णिनि, णिनि इत्यस्य तत्र इन् अवशिष्यते। पूर्ववत् जानीमः वयं। कथयति तर्हि का स्थितिः लब्धा? हरिद्रु इन्। ततः अग्रे कथयति व्याख्याता ओर्गुणः, नाम हरिद्रु इत्यत्र यः ओकारः वर्तते स गुणः। हरिद्रो इन्। ततः कथयति आदिवृद्धिः। इन् णित् खलु, अतः तद्धितेषु जामादेः इत्यनेन आदिवृद्धिर्भवति। हारिद्रु इन्, एवं खलु।
नैव नैव हारिद्रो इन् अवादेशः हारिद्रव् इन् हारद् हारिद्रविन् बहुवचने जसि सति हारिद्रविणः हारिद्रविणः इति आदौ आगच्छति ततः परन्तु ततः पूर्वमपि हारिद्रविन् इति शब्दः खलु सिद्ध्यति तत्र कथयति हारिद्रविन् शब्दात् अध्येत्रणः तदधीते तद्वेद इत्यनेन यः अण विधीयते यतः सः अपि अर्थः अत्र अपेक्षितः एव छन्दो ब्राह्मणानि तद्विषयाणि इति अनुरोधः तन्न विस्मर्तव्यम् सम्यक् अध्येत्रणः प्रोक्तार्लुक् इति लुग् इति भावः प्रोक्तार्लुक् इत्यनेन लुग् भवति इति तर्हि हारिद्रविन् इत्येव अवशिष्यते तर्हि हारिद्रविन् इत्यस्मात् जसि सति हारिद्रविणः अट्कुवाङ्मम् इत्यनेन णत्वे च सति हारिद्रविणः इति रूपं सिद्धं भवति इत्यर्थः सम्यक् अग्रे कथयति हरिद्रुः छगली तुम्बुरुः उपल इति चत्वारः कलापिशिष्याः इति चत्वारः कलापिनः शिष्याः वर्तन्ते इत्यर्थः हरिद्रुः छगली तुम्बुरुः इत्यपि अस्ति तर्हि एतेभ्यः शिष्येभ्यो अपि कलापिशिष्येभ्यः अपि णिनि सति ततः प्रोक्ता लुक् नाम अध्येत्रणः लुकि सति अन्यानि अपि रूपाणि भवितुमर्हन्ति सम्यक् अग्रे कथयति तुम्बुरुः इत्यपि खलु एकः शब्दः अस्ति नाम एकः शिष्यः वर्तते अस्य शिष्येषु अन्यतमः तुम्बुरुणा प्रोक्तम् अधीयते तौम्बुरविणः इति रूपं भवति अस्तु ततः अपि पूर्वम् अन्यः कः शब्दः पठितः छगली इति शब्दः तर्हि छगली शब्दात् णिनिः भवितुमर्हति खलु का स्थितिः तर्हि भवति छागली इन् इलोपः छागलिन् छागलिनः इति रूपं भविष्यति नाम छगलिना प्रोक्तम् अधीयते इत्यस्मिन् अर्थे छागलिनः इति रूपं भविष्यति नैव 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 तन्न भविष्यति तत्र तु कश्चन छगलिनो ढिनुक् इति वक्ष्यते इति कथयन्नस्ति अतः मया असङ्गतमेव निर्मितम् अस्तु भवतु नाम तर्हि तुम्बुरु नाम अस्तु क्रमशः एव वदन्नस्ति नाम चतुर्णामपि शिष्याणां क्रमशः एव व्यवस्थां कथयन्नस्ति व्याख्यातः अग्रे किं कथयति पश्यन्तु तुम्बुरुणा प्रोक्तम् अधीयते तौम्बुरविणः एवं खलु किमपि नास्ति तुम्बुरु इत्यस्मात् शब्दात् णिनि प्रत्ययः ओर्गुणः अवादेशः आदिवृद्धिः तौम्बुरविन् इति भवति ततः अणप्रत्ययः तस्य लुक् अतः तुम्बुरुणा प्रोक्तम् अधीयते ये ते तौम्बुरविणः भवन्ति इत्यर्थः अग्रे कथयति छगलिनस्तु ढिनुग् वक्ष्यते चतुर्षु शिष्येषु छगली अपि वर्तते खलु तस्मात् ढिनुक् अग्रे वक्ष्यते छगलिनो ढिनुक् इत्येव अग्रे आगमिष्यति तदग्रे वक्ष्यते चतुर्थः कः शिष्यः उलपः उपलः इति पठितं वयं न इति पठितं वा मया न उलप इति अस्ति अतः तत्र कथं विग्रहः उलपेन प्रोक्तम् अधीयते ते के औलपिनः इति एवं खलु अतः तत्र उलप इति शब्दात् णिनि प्रत्ययः णिनि प्रत्ययान्तात् तत्र णिनि प्रत्ययान्तात् तत्र अस्माभिः तदेव तदधीते तद्वेद इत्यस्मात् अणप्रत्ययः इत्यनेन अणप्रत्ययः भवति प्रोक्तार्लुक् इत्यनेन तस्य लुग् अपि भवति तदपि अवगन्तव्यम् अतः औलपिनः इति रूपं भवति पूर्वदेव सिद्धिः हारद्रविणः इत्यादिवत् अत्र उकारान्तं नास्ति अतः ओर्गुणः इत्यादिप्रसङ्गः प्रकृते नास्ति इत्येतावानेव भेदः अस्ति सम्यक् इति तु कलापिनः
अन्तेवासिभ्यः, अन्तेवासिनां शिष्यः, तेभ्यः प्रकृते णिनि प्रत्ययः, तस्माच्च प्रोक्ताणः लुकः तदधीते वेद इत्यस्य अणः लुकः उदाहरणानि इमानि दृष्टानि। इदानीम् अग्रे कथयति, किं पश्यन्तु, वैशम्पायनान्तेवासिभ्यः इति मूले उक्तं खलु, वैशम्पायनान्तेवासिभ्यः नाम उदाह्रियते इति शेषः। वैशम्पायनः कश्चन, तस्येपि शिष्याः आसन्। तत्र उदाहरति, किम्, आलम्बिन इति, मूले एकमेव उदाहरणं दत्तं खलु, आलम्बिन इति। एवं खलु, तत्र कथयति, व्याख्याता कथयन्नस्ति, नाम सर्वान् शिष्यान् परिगणयन्नस्ति। किं कथयति, आलम्बिः कलिङ्गः, कमलः, रुचाभः, आरुणिः, ताण्ड्यः, श्यामायनः, कठः, कलापी इति नववैशम्पायनशिष्याः, इति नववैशम्पायनस्य शिष्याः आसन्। एवं खलु, कलापिनस्तु 4 एव आसन्, वैशम्पायनस्य एते 9 शिष्याः आसन्। तत्र कथयति, मूले आलम्बिशब्दम् आदाय खलु उदाहरणं प्रदत्तं। कथयति तत्र आलम्बिशब्दात्, आलम्बिशब्दः इकारान्तः, एवं खलु, आलम्बिशब्दात् अध्येत्रणः अध्येत्रणः प्रोक्ते णिनिः। एवं खलु, अध्येत्रणः प्रोक्ते णिनिः। तथा कथम्, आदौ प्रोक्तणिनिः आदौ भवेत् खलु, यतः रूपं साधनीयमस्ति आलम्बिनः इति खलु। आलम्बिनः इति रूपं साधनीयं, विग्रहः कथम्, आलम्बेन प्रोक्तम् अधीयते इति खलु साधनीयं रूपं। तर्हि आलम्बिशब्दात् अध्येत्रणपूर्वं नागच्छति, प्रोक्तार्थः णिनिः पूर्वम् आगच्छति, यतः पूर्वम् उदाहरणानि साधितानि तद्वदेव खलु अत्रापि। अतः प्रोक्ते णिनेः अध्येत्राण इति वक्तव्यम् इति अहं चिन्तयामि। ततः अग्रे कथयन्नस्ति, पश्यन्तु, आलम्बिन् शब्दात् अध्येत्रणः प्रोक्ता लुक् इति लुक् इति। पुनः अग्रे आलम्बिन् इति नकारान्तं शब्दं स्वीकुर्वन् अस्ति। वा न वा? अपि च यत्र परिगणनं कृतं तत्र तु आलम्बिः इति कथयन् अस्ति। तर्हि आलम्ब इति नास्ति खलु, अकारान्तता अस्य शब्दस्य नास्ति खलु। वा न वा? अतः प्रकृते आलम्बि इति यदि मूलशब्दः स्वीक्रियते, वस्तुतः मूलशब्दः आलम्बि इति स्वीकर्तुं, मूलशब्दः आलम्बि इति यदि स्वीक्रियेत, तस्मात् णिनि प्रत्ययः विधीयेत। चिन्तयन्तु, इकारान्तं शब्दं, यतः एषः परिगणनं कुर्वन्नेव अस्ति। आम्, सत्यं, सम्यगेव कथयन्नस्ति। आलम्बिशब्दात् कः प्रत्ययः? णिनि प्रत्ययः। अणप्रत्ययस्तु न आदौ णिनि प्रत्ययः। केन? कलापि वैशम्पायनान्तेवासिभ्यश्च इत्यनेन णिनि प्रत्ययः। का स्थितिः जाता? आलम्बि। आलम्बिति इकारान्तः, इकारान्तमेव स्वीकुर्वन्तु। आलम्बि इन् पर्जन्यविलक्षणवृद्ध्या आदिवृद्धिः, तदेव भसंज्ञया इलोपः, आलम्ब इन्, आलम्बिन्। तत्र कथयन् अस्ति, आलम्बिन् शब्दात् अध्येत्रणः नाम तदधीते, तद्वेद इत्यनेन यः अणविधीयते, प्रोक्ता लुक् इति लुक्, नाम तेन लुक् भवति इत्यर्थः। सम्यक्। तर्हि आलम्बिन् इति रूपमेव सिद्ध्यति, तस्य प्रथमाविभक्तेः बहुवचने आलम्बिनः इति रूपं भवति। अत्र किञ्चित् परिष्करणीयमिति भाति। किमुक्तवान्? आलम्बिशब्दात् अध्येत्रणः प्रोक्ते णिनिः। एवं वक्तव्यम्। आलम्बिशब्दात् प्रोक्तात् णिनेः अण इति किञ्चित् मम भाति, अथवा प्रकारान्तरेण अत्र सङ्गतिः कर्तव्या वा इति द्रष्टव्यम्।
भवतु नाम अद्यतनपाठे तावत् एतावदेव भवतु। अग्रिमः विशेषः एतत् सूत्रगतः। अन्यानि च उदाहरणानि वयं अग्रिमे पाठे द्रक्ष्यामः। अत्रैव मङ्गलं भवति। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अस्माकं क्रमे तद्धितेषु शैशिकप्रकरणस्यास्य 32 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।